शंकराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। नमः शंकर शारदाभ्याम्। भवद्भ्यः सर्वेभ्यः शुभकामनाः। इदानीं शतकं काव्यं प्रचलदस्ति। तत्र अद्य पठनाय श्लोकः वर्तते 11 संख्याकः। शक्यो वारयितुम् इति नामाख्यम्। अस्य पद्यस्य पठिष्यमाणस्य आलोचयिष्यमाणस्य सन्दर्भः अस्ति, प्रसङ्गः अस्ति मूर्खस्य मूर्खत्वं यद् भवति, जडस्य जडत्वम् अप्रतीकार्यम् इत्येव अस्य श्लोकस्य प्रसङ्गः। नाम मूर्खः यदि मूर्खताम् आचरत्, तस्य मूर्खतां विलोक्य सज्जनेन अमूर्खेण तदर्थं प्रयासः न कर्तव्यः इति आशयः। तमपि आशयं वयम् अनेन श्लोकेन स्पष्टीकरिष्यामः। आदौ श्लोकम् उच्यते। शक्यो वारयितुं जलेन हुतभुक् छत्रेण सूर्यातपो नागेन्द्रो निशिताङ्कुशेन समदो दण्डेन भूगर्भवौ व्याधिर्भेषजसंग्रहैश्च विविधैः मन्त्रप्रयोगैर्विषम् सर्वस्यौषधमस्ति शास्त्रविहितम् मूर्खस्य नास्त्यौषधम् सर्वस्यौषधमस्ति शास्त्रविहितम् मूर्खस्य नास्त्यौषधम्। अत्यन्तं यादृशः चारु श्लोकः तादृक् अस्य अर्थः। इदानीं पदच्छेदः क्रियते। शक्यो नाम शक्यः, शक्यः वारयितुं जलेन उत भुक् छत्रेण सूर्यातपः नागेन्द्रः निशिताङ्कुशेन समदः दण्डेन गोगर्धवौ व्याधिः भेषजसंग्रहैश्च व्याधिः एकं पदं भेषजसंग्रहैः च अलग पद है विविधैः मंत्रप्रयोगैः विषम सर्वस्य औषधम् अस्ति शास्त्रविहितम् मूर्खस्य नास्ति औषधम्। नास्त्यौषधम् इकारस्य स्थाने यकारः इको यनचि इति सूत्रेण सर्वस्य औषधमस्ति अत्र आदेन गुणः इत्यनेन अत्र गुणसन्धिः सर्वस्य तत्र सर्वस्य औषधमस्ति न, अत्र पूर्वसन्धिः मन्यताम्। व्याधिः अत्र एवम् अत्र पदानि विच्छिन्नानि भवन्ति। क्वचित् विसर्गस्य स्थाने ओकारः दृश्यते। शक्यो समदो एतादृशेषु स्थले तत्र व्याकरणे काचित् सन्धि नियमावलिः वर्तते। सन्धिश्च नियमः, सन्धेः नियमः वर्तते। तत्र सूत्रद्वयम् अवश्यं
अवधेयं भवति एकं तावत् भो भगो अगो अपूर्वस्य योषि इति। एकं च भवति हलि सर्वेषां। यदि अन्ते पदस्य अन्ते अचवर्णः अस्ति, तदुत्तरं च विसर्गः अस्ति, तस्य विसर्गस्य स्थाने भो भगो अगो अपूर्वस्य योषि इति सूत्रानुसारं यकारः भवति विकल्पः। यकारः भवति तादृशस्य यकारस्य विसर्गस्थस्य लोपः साकल्यस्य इति सूत्रानुसारं वैकल्पिकं वारणं भवति, नाम विकल्परूपेण वारणं भवति लोपः इति। एकवारं लोपः भवति चेत् यकारस्य लोपः भवति देव इह देवः इय, क्वचित् भवति न भवति तर्हि देवायः एवं। अत्र ओत्पसन्धिः वर्तते, तो हसि च इति सूत्रानुसारं विसर्गस्य स्थाने ओत्वं भवति यदि परे हल प्रत्याहारस्य कश्चित् वर्णः पठितो भवति। शक्यो वारयितुम् इत्यत्र वकारः हसि इति प्रत्याहारे अस्ति, यकारोत्तरवर्ती यः सकारः तत् उ भवति, पुनः प्रक्रियानुसारं तत् उत्तम भवति अभिगुणः इत्यनेन। तो यदि हलवर्णः अग्रे भवति ततः पूर्ववर्तिनः विसर्गस्य स्थाने उत्तम भवति। यदि अकारः अस्ति परे विसर्गात् परे तर्हि विसर्गस्य स्थाने ओ भवति, रामः अर्चनीयः रामोर्चनीयः, एवं कदाचित् अवगन्तव्यम्। अस्तु, इदानीं पदानां परिचयः भवति। शक्यो, शक्यः इति पदं शक्लवि धातुः, तस्य रूपं शक्नोति, शक्नुतः, शक्नुवन्ति, शक्नुवन्ति। शक्लवि शक्तौ इति कश्चित् धातुः अस्माभिः स्कृतव्यवहारे प्रयुज्यते। तथा भूता धातोः यत् प्रत्ययः भवति शक्यः, शक्यम् एवं रूपम्। शक्लवि धातोः यत् प्रत्ययेन पुल्लिङ्गे शक्यः इति रूपं सिद्ध्यति। वारयितुं वृणु वर्णने व्री धातु, वृणु न व्री, व्रीवर्णे, क्षम्यतां वरणे, वृणुते, वृण्वाते, वृण्वते, वृणोति, वृणुते, वृण्वते, एवं तादृशा धातोः निच् प्रत्ययः भवति वारयति। वारयति निच् प्रत्ययस्य रूपं व्रीधातोः। तथा धातोः तुमुन् प्रत्ययः वर्तते, वारयितुम्। अस्य अर्थः भवति रोद्धुं, नियमयितुं, नियन्त्रयितुम् इति। अव्ययं पदं जलेन, जलम् इति रूपं भवति, जलं जले जलामि, जल इति प्रकृतिः। अकारान्तः पुल्लिङ्गः, अकारान्तः नपुंसकलिङ्गः जलशब्दः, नपुंसकलिङ्गे जलं जले जलामि, तृतीयैकवचने जलेन। नीरेण, वारिणा, हुतभुक्, हुतभुक् इति पदं समस्तं वर्तते। अत्र हुतम् एकं पदं, भुक् इति एकं पदम्। हुत इति पदस्य परिचयः हुदानादानयोः, जुहोत्यादिगणस्य आदिमः धातुः हुदानादानयोः। हु धातुः दाने अदाने च, दान अदानम् इत्यस्मिन् अर्थे भवति। अत्र किञ्चित् विशिष्टं दानं भवति। सामान्यरूपेण वयं कस्मैचिदपि वस्तु दद्मः तर्हि तद् दानं सामान्यम् इति कथ्यते। यदि तदेव दानं वयं
प्रक्रिया कर्म कांड निमित्त प्रक्रिया विधिना यदि दद्मः तद्भवति हुतम्। तो हुतम् इत्यस्य अर्थः भवति यज्ञ क्रिया माध्यमेन यज्ञशालायां दत्तं द्रव्यं तद्भवति हुतम्। हवनीकृतम् वयं हविष्यादिकम् अग्नौ दद्मः, अग्नौ दद्मः अग्ने दद्मः इति तदा हुतं भवति। हवन रूपेण अग्नौ प्रेक्षणम् इति। तो हुतम् इति वदति। हू धातोः क प्रत्ययेन हुतम्। अग्निनिमित्त समर्पणम् इति हविष्यान्नं हुतम्। तद्द्रव्यं यः खादति स भवति हुतभुक्। अवगम्यते? अग्ने यत् यद् दीयते तत्तद् यः खादति यः भुङ्क्ते स भवति हुतभुक्। तो हुतभुक् इति शब्दस्य अर्थः अग्निः। भुक् इति शब्दे भुज धातोः उभयपदी वर्तते, किन्तु आत्मनेपदी यः धातुः भुज धातुः तस्य अर्थः भवति भोजनव्यापारः। भुज धातोः आत्मनेपदिनः भुज धातोः विप्रत्ययेन भुक् इति रूपं भवति। भुक् इत्यस्य अर्थः भवति अग्निः। सरित् शब्दवत् भवति, पुल्लिंगे भवति। अत्र प्रथमा एकवचने हुतभुक् शब्दः। छत्रेण, छत्रम् इति शब्दः अकारान्तः नपुंसकलिङ्गिकः। तृतीया एकवचने छत्रेण। सूर्यस्य उष्णतया प्रकाशतया यः घर्मः भवति तस्माद् रक्षितुं यद् वस्तु स्वीक्रियते तद् भवति छत्रम्। ग्रीष्मकाले सूर्यस्य महान् घर्मः भवति, महान् आतपः भवति, महत् तपः भवति, तस्माद् रक्षितुं यद् ध्रियते तद् भवति छत्रम्। छत्रं नाम आतपत्रम्। सूर्यातपः अत्रापि समासः। सूर्य इति एकं पदं, तपः इति। प्रसवे इति धातोः सूयते सूयते सूयन्ते सूयते सचराचरम् इति गीतादि वदति। जगति चराचरं अथवा चराचरं जगत् यः सूयते स्वप्रकाशेन नित्यनूतनम् उद्भासयति सः भवति सूर्यः। तो सूर्य धातोः सूर्य इति शब्दः निष्पन्नः। सूर्यः प्रसिद्धः शब्दः। तस्य आतपः, आतपः अकारान्तः पुल्लिङ्गः शब्दः भवति। सूर्यसम्बन्धी उष्णता द्योतकः सूर्यात्। नागेन्द्रः अत्रापि समासः। नाग इति पदम्, इन्द्र इति पदम्। नाग इति पदस्य अर्थः भवति गजः। अकारान्तः पुल्लिङ्गः नागशब्दः। तस्य इन्द्रः नाम स्वामी, सः भवति नागेन्द्रः। नागेन्द्रशब्दः रामशब्दवत् प्रथमा एकवचने। गजराजः। निशिताङ्कुशेन, निशित इति शब्दः कोशादौ तीक्ष्णे तीव्रे अर्थे च पठितः। निशितः नाम तीक्ष्ण। अंकुश इति पशुनोदन रूपं लोहमयं वस्तु भवति, तदेव अंकुश इति पदेन कथ्यते।
वस्तुओं को हम जिस से हम कंट्रोल करते हैं, लोह का तार जैसा होता है, और जो कहते हैं उसको हम अंकुश कहते हैं, डोरी जैसी होती है। पशु नोदन रूपम लोहमयम वस्तु अंकुश। निशितांकुश इति शब्दः अकारान्तः पुल्लिंग। तृतीय एकवचन निशितांकुश। समदः मदहर्षे मदि गर्भे इति धातुः। तादृशा धातोः णिच प्रत्ययेन भवति मादयति। मद्धातोः णिच प्रत्ययस्य मद्धातोः अच प्रत्ययेन मदः इति शब्दः सिद्ध्यति। तस्य अर्थः भवति गर्वः अभिमानं च। मद सहितः भवति सः समदः, अभिमानी। अकारान्तः पुल्लिङ्गः, प्रथम एकवचने समदः। समासः वर्तते अनन्तरं वदामि। दण्डेन, दण्डशब्दः अकारान्तः पुल्लिङ्गः। आम्, यष्टि तस्य पर्यायः यष्टिः। तृतीय एकवचने दण्डे। गोगर्धभौ, गोगर्धभौ इत्यत्रापि समासः। गो इति पदं स्त्रीलिङ्गे ओकारान्तः गो शब्दः पुल्लिङ्गे भवति वृषभवाचकः, स्त्रीलिङ्गे भवति चेत् धेनुवाचकः। अत्र गो शब्दः ओकारान्तः पुल्लिङ्गः। गर्धभ इति शब्दः, गर्धभः अकारान्तः पुल्लिङ्गः। गो गर्धभौ इति पदयोः समासेन अत्र गोगर्धभ इति शब्दः भवति अकारान्तः पुल्लिङ्गः, प्रथमाद्विवचने रूपम्। गर्धभ इति शब्दस्य अर्थः राषभः, गो इत्यस्य अर्थः वृषभः। व्याधिः, ऋयुत्सर्ग आङ् उपसर्ग धा धातुः की प्रत्ययः व्याधिः इति शब्दः। हरिशब्दवत् अत्र प्रथमा एकवचने व्याधिः। शरीरगतः यः रोगः स एव व्याधिपदेन उच्यते। भेषजसङ्ग्रहिश्च अत्र समासः। भेषज इत्येकं पदं, सङ्ग्रहे इति एकं पदं। भेषज इति पदं भवति। भिषक् इत्यस्य अर्थः वैद्यः, भिषक्। और भिषक् सम्बन्धी यद् भवति तद् भवति भेषजम्। तो भिषक् किं ददाति? औषधादि ददाति। वैद्य औषधादि ही देता है, तो भेषज कहते हैं औषध को। भिषक् इति शब्देन अण् प्रत्ययः भवति। भेषज इति शब्दः भवति विशेषण शब्दः। अत्र अकारान्तः नपुंसक लिङ्गः भेषज शब्दः। संग्रह, संग्रही इति सम उपसर्ग पूर्वकस्य ग्रह उपादाने धातोः घय प्रत्ययेन संग्रह इति शब्दः सिद्ध्यति। अकारान्तः पुल्लिङ्गः। संग्रह इति शब्दस्य अर्थः सञ्चयः, संकलनीकरणं, संकलनं। तृतीया बहुवचने भेषज संबंधी संग्रह, संकलनं। च इति समुच्चयार्थकम् अव्ययम्। विविधैः, विविध इति शब्दः विधा नाम प्रकारः। विविध इति शब्दः अस्ति विविध, विधा नाम प्रकारः। विशिष्टा विधा यत्र सः विविधः।
विविध इति शब्दः विशेषण शब्दः अत्र अकारान्तः विविध इति शब्दः पुल्लिंगे तृतीया बहुवचने पठितः विविधैः इत्यस्य अर्थः अनेक प्रकारे मंत्र प्रयोगैः इदमपि पदं समस्तं मंत्र इति शब्दः प्रयोग इति शब्दः मंत्र इति शब्दः अकारान्तः पुल्लिङ्गः प्रयोग इति शब्दः प्रोपसर्ग युजुर्योगे धातुना घञ प्रत्ययेन प्रयोग इति शब्दः सिद्ध्यति अकारान्तः पुल्लिङ्गः द्वयोः पदयोः समासे तृतीया बहुवचने मंत्र प्रयोगः इति पदं भवति मंत्र इति पदस्य अर्थः ध्याने यः देवः स्तूयमानः भवति यः देवः ध्यानस्य विषयः भवति तस्य ध्यानाय श्लोक रूपं वाक्यं मंत्र विषम विष इति शब्दः अकारान्तः नपुंसकलिङ्गः द्वितीया एकवचने अत्र प्रथमा एकवचने सर्वस्य सर्वादिगण गणे प्रथम स्थाने अस्ति सर्वशब्दः पुल्लिङ्गे षष्ठी एकवचने सर्वस्य अर्थः समस्तस्य औषधम् औषधम् इति शब्दः स्त्रीलिङ्गे औषधिः नपुंसकलिङ्गे औषधम् अत्र अकारान्तः नपुंसकलिङ्गः औषधम् इति शब्दः प्रथमा एकवचने अस्ति अस् धातोः शास्त्रविहितम् इति पदद्वयं द्वयोः समासः शास्त्रम् इति पदं शास्त्र धातोः शास्त्री इति भवति शास् धातोः ष्टुनप्रत्ययेन शास्त्रम् इति पदं भवति शास्त्रम् विहितं वियुत्सर्ग धा धातोः प्रत्ययेन विहितम् इति पदम् मूर्खस्य अकारान्तः मूर्ख शब्दः षष्ठी नास्ति स्पष्टमेव औषधम् स्पष्टमेव एवं भवति एतेषां पदपरिचयः इदानीम् एतस्य कथम् अन्वयः भवेत् इति धिया आदौ जानीयुः प्रधानम वाक्यम चेतव्यम प्रधान वाक्य को आपको निकालना है प्रधानम वाक्यम अत्र वर्तते सर्वस्य सर्वस्य औषधम अस्ति शास्त्र विहितं सर्वस्य औषधम अस्ति मूर्खस्य औषधम नास्ति सर्वस्य शास्त्र विहितं औषधमस्ति मूर्खस्य औषधम ये प्रधान वाक्य है इस प्रधान वाक्य के कुछ छोटे छोटे लघु लघु वाक्य हैं उन लघु वाक्य के लिए आपको कर्तृ क्रिया कर्म आदि नाम पदानाम ज्ञानम आवश्यक है अत्र लघु लघुषु वाक्येषु तत्र वाच्यप्रकारः वर्तते कर्मवाच्यमिति कर्मवाच्यस्य कर्तरि तृतीया विभक्तिः भवति कर्मणि प्रथमा विभक्तिः भवति क्रिया च कर्म पदस्य वचनानुगुणं भवति पश्यन्तु
अत्र पूर्वस्मिन् चरणे प्रथमे चरणे तृतीयान्तं पदं किमस्ति जलेन इति कर्ता। अत्र प्रथमान्तं पदं किं वर्तते हुतुभुक्। हुतुभुक् इति स्वीकृतं। पुनः क्रियापदं वर्तते वारयितुं शक्यः तदन्तक्रिया। हुतुभुक् जलेन वारयितुं शक्यः। अत्र यत्र तृतीया विभक्तिः वर्तते अत्र कर्तरि नास्ति, अत्र करणे स्वीक्रियते। करणे स्वीक्रियतां कर्तरि स्वीक्रियतां। वाक्यस्य स्थितिः तु वाक्यस्य स्वरूपं तु कर्मवाच्यमेव, चिन्ता नास्ति तत्र। इदानीम् अन्वयज्ञानाय वदामि। जलेन हुतुभुक् वारयितुं शक्यः। छत्रेण सूर्यातपः वारयितुं शक्यः इति। निशितां कुशेन समदः नागेन्द्रः वारयितुं शक्यः। वही बार बार आपको लगाना है। दंडेन गोगर्धवौ, अब वारयितुं शक्यः नहीं करना है, वारयितुं शक्यं करना है, ठीक है। भेषज संग्रही च व्याधिः वारयितुं शक्यः। विविधैः मंत्रैः विविधैः मंत्रप्रयोगैः विषम वारयितुं शक्यम्। ये हो जाएगा। फिर होगा सर्वस्य शास्त्रविहितम् औषधम् अस्ति किन्तु मूर्खस्य औषधं नास्ति। एतादृशं सरलभूतम् अन्वयज्ञानं भवति, वाक्यं भवति। स्पष्टं? देखिए अन्वय स्पष्ट है। जलेन हुतुभुक् वारयितुं शक्यः। छत्रेण सूर्यातपः वारयितुं शक्यः। समदः नागेन्द्रः अथवा निशिताङ्कुशेन समदः नागेन्द्रः वारयितुं शक्यः। दण्डेन गोगर्धवौ वारयितुं शक्यौ। भेषजसंग्रही च व्याधिः वारयितुं शक्यः। विविधैः मंत्रप्रयोगैः विषं वारयितुं शक्यं। सर्वस्य शास्त्रविहितम् औषधम् अस्ति किन्तु मूर्खस्य औषधं नास्ति। एवं वाक्यं भवति। क्वचित् एवमपि दीयते हुतुभुक् जलेन वारयितुं शक्यः। एवं रीत्यापि कर्तुं शक्यते। प्रथमान्तं पदम् आदौ योजयित्वा तृतीयान्तं पदम् अनन्तरं योजयित्वापि अन्वयः कर्तुं शक्यते। अस्तु, इदानीं विवरणं क्रियते। आशयः बुद्धिगतः अस्ति। मूर्खः मूर्खतां यदि आचरति तस्य मूर्खतां विलोक्य मूर्खतां तदीयां वारयितुं प्रतीकारः प्रतिशोधः न कर्तव्यः इति आशयः अस्ति श्लोकस्य प्रसंगः। पश्यन्तु कथं मूर्खस्य मूर्खतां विलोक्यापि अक्षिणी नेत्रपिधानं कर्तव्यं, प्रतिशोधः प्रतीकारः न कर्तव्यः। किमर्थं? तदपेक्षार्थं वदति कविः। जलेन नाम वारिना हुतुभुक् नाम अग्निः वारयितुं शक्यः। यदि अग्निः दहति, पर्वतः अग्निमान् अस्ति, पर्वतः अग्निना
ज्वलन् अस्ति तर्हि तस्य पर्वतस्य ज्वलनं वारयितुं रोद्धुं जलं पर्याप्तं भवति। जलेन पर्वतस्थम् अग्निं वारयितुं शक्नुमः। एवमेव जलेन जलमाध्यमेन हुतभुक् अग्निः वारयितुं शमयितुं शक्यः समर्थः। जलम अग्नि शांत्यर्थम समर्थम। अग्नि निवारकम जलम भवति। छत्रेण सूर्यात् तपः इति। यदि ग्रीष्मर्तौ सूर्यः महान् तपति, सूर्यस्य घर्मः महान् वर्तते, सूर्यस्य तापः अति असह्यः वर्तते, तमपि आतपम् असह्यं सहन अयोग्यं वारयितुं निवारयितुं छत्रं पर्याप्तं भवति। वयं छत्रं धरामः चेत् सूर्यातपं वारयितुं शक्नुमः। अतएव छत्रेण सूर्यातपः वारयितुं शक्यः भवति। छत्रेण आतपत्रेण आत्मात् यः रक्षां करोति स तद्भवति आतपत्रम्। आतपत्रेण छत्रेण सूर्यस्य आतपः सूर्यस्य उष्णता वारयितुं नियन्त्रयितुं एवं एतदपि भवितुमर्हति। नागेन्द्रः निशिताङ्कुशेन। समदः नागेन्द्रः। समदः नागेन्द्रः। यदि गजः उन्मत्तः भवेत्, गजः उन्मत्तः भवेत्, अभिमानी भवेत्, सर्वत्र उत्पाती भवेत्, तादृशः गजः केन निवारयितुं शक्यः? तस्मिन् विषये वदति। यदि गजः अपि समदः वर्तते, उन्मादी वर्तते, उत्पाती वर्तते, सोऽपि निशिताङ्कुशेन तीक्ष्णेन अंकुशेन गजनोदन रज्जु रूप माध्यमेन वारयितुं निवारयितुं शक्यः। तो हाथी भी यदि गर्वीला क्यों ना हो, वो भी तीक्ष्ण अंकुश से वश में किया जा सकता है ना? ये भी संभव है। दंडेन गोगर्धवौ। यदि गौः वृषभः यदि प्रमादी भवेत्, उद्घाती भवेत्, गर्दभः अपि कुंभकारस्य कार्यं न कुर्यात्, सोऽपि स्वलक्ष्यविहीनः भवेत्, एतौ द्वावपि गौः गर्दभश्च पशुरूपौ दंडेन दंड ताडनेन दमयितुं वशीकर्तुं शक्यः। तो वृषभ भी, बैल और गधा भी यदि अनियंत्रित हो जाए तो अनियंत्रित वृषभ और गर्दभ को भी दंड से दमित किया जा सकता है, नियंत्रित किया जा सकता है। ये तदपि संभव। और अथ किम, और व्याधि भेषज संग्रही च नाम। और यदि व्याधि अस्ति, व्याधि आदि व्याधि, यदि शरीर
संबंधी कष्टं भवति, शरीर संबंधी कश्चित् रोगः भवति, सः व्याधिः इति कथ्यते। यदि मनसि कश्चित् विकारः उत्पन्नः, मनसि कश्चित् कष्टविशेषः सञ्जातः, सः मनसा एव सर्वं सहते, किमपि न भाषते, तादृशं कष्टम् आदिशब्देन उच्यते। अतः आदिव्याध्योः मध्ये अयं भेदः। व्याधिः भवति शरीरगतः ज्वरादिः रोगः, मनस्गतः मनोगतः रोगस्य नाम भवति आदिः। व्याधिः नाम शरीरगतः रोगः ज्वरादि। यदि शरीरे ज्वरः आगतः, फीवर आगतं, तदपि भेषज संग्रहेश्च भेषजानाम् औषधानां संग्रहे नाम संकलनैः वारयितुं शक्यः, उपचरितुं शक्यः। यदि रोग लग जाए, कोई भी रोग, एक छोटा ही रोग ना हो, कोई भी, तो वो भी यदि औषधियों यदि सही दिशा में ली जाए, औषधियों का डोज यदि सही दिशा में लिया जाए, तो व्याधि भी रोकी जा सकती है। वारयितुं शक्यः, अनुकूलयितुं शक्यः। अनुकूल क्या, रोग भी बढ़ाया जा सकता है। संग्रह पद से कहने से यह है कि एक औषधि से शांत ना हो, दो से ना हो, बहुत बार बहुत से डॉक्टरों से मिलेगा, परिचय करेगा, बहुत से डॉक्टरों से सही दिशा लेगा, औषधि लेगा, तो वो व्याधि अवश्य ही चली जाएगी। इसलिए भेषज संग्रह। फिर कहा विषम। यदि कश्चित् सर्पादिना दष्टः, सर्पः तं दशति, तो सर्पादि दशन भक्षितः यह जनः तस्य शरीरे सर्वत्र विषं प्रसृतं भवति। तो तादृशं विषं वारयितुं विविधैः मंत्रप्रयोगैः, अनेकविधैः मंत्रप्रयोगैः, मारण मोहन वश्य स्तंभन उच्चाटन आदिभिः मंत्रैः विषम, विषस्य उत्तारणम, हिंदी में बोलते हैं विष को उतारना, विषोत्तारणम मंत्र प्रयोगैः वारयितुं, इसको दूर किया जा सकता है। ग्रामे तादृशी कथा जनानां करणे अस्ति यत् बहवः मंत्रादि प्रयोगेन विषम उत्तारयन्ति, विषम बहिष्कुर्वन्ति इति। यदि विषमपि अस्ति शरीरे, सर्पादि दशन विषय संबंधी यदि विषमस्ति, सर्प दंश समुद्भूतं विषम, तदपि विविधैः मंत्रप्रयोगैः, अनेकविधैः मारण मोहन स्तंभन उच्चाटन इत्या मंत्राणां विधा सन्ति। तो मंत्र प्रयोगैः, मंत्र प्रयोग कौशलैः विषम उत्तारयितुं शक्यः, निवारयितुं शक्यः। एतत् सर्वमपि कथञ्चित् साधयितुं शक्यते। अग्निः अपि जलेन प्रदीप्तः, अग्निः अपि प्रदीप्तः उज्ज्वलितः अग्निरपि जलमात्रेण वारयितुं नाम रोद्धुं समर्थः अस्ति। सूर्यस्य महद्धर्मः अपि आतपः अपि
आतपत्रेण अनुकूलयितुं शक्यः। गर्वितः गजराजः अपि तीक्ष्णेन अंकुशप्रहारेण निवारयितुं समर्थः। दण्डेन वृषभः गर्दभश्च दमयितुं शक्यौ। विषमपि मन्त्रादिप्रयोगेन उत्तारयितुं शक्यमस्ति। शरीरगतः रोगः अपि विविध औषधि सेवनेन दूरीकर्तुं शक्यः। एतत् सर्वस्य औषधम् अस्ति, सर्वस्य औषधमस्ति शास्त्रीयम्। तो सर्वस्य नाम समस्त पदार्थस्य, समस्तस्यापि समस्या विशेषस्य शास्त्र विहितम, शास्त्र दिशा निर्दिष्टम, ऋषिभिः प्रणीत शास्त्र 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 प्रतिपादितमपि औषधम उपचारः अस्ति। किंतु परंतु मूर्खस्य विवेक शून्यस्य जड़मतेः औषधम शास्त्र विहित उपचारः नैव संभवति इति आशय। स्पष्ट है श्लोक। हिंदी में यदि कहें तो देखिए, यदि अग्नि तेज जल रही है, प्रदीप्त अग्नि है, वो भी जल से शांत की जा सकती है, अवरुद्ध की जा सकती है। आप बड़ी बड़ी यज्ञशालाओं में देखें, आप फायर ब्रिगेड तो समझ ही रहे होंगे। पूरी कॉलोनियों की कॉलोनी जब अग्निमय हो जाती है तो फायर ब्रिगेड क्या है, जल ही है, तो उससे अग्नि जो है शांत की जा सकती है। यज्ञ में भी देखिए, ब्राह्मण आदि जब अग्नि प्रदीप्त हो जाती है, यज्ञ विधि से बाहर आने लगती है, तो जल बिंदु प्रक्षेपण से वो अग्नि को शांत करते, बिल्कुल शांत नहीं करते हैं, मूल से शांत नहीं करते हैं, फिर भी अनुकूल करते हैं। सूर्य ग्रीष्म ऋतु का है, अत्यधिक प्रखरभूत है और उसका जो ताप जो है असह्य है, किंतु आप छाता इत्यादि का आचरण करेंगे तो आप अपने को तो सेव कर ही सकते हैं। सूर्य के आतप को कुछ देर तक तो आप रोक ही सकते हैं। यदि गर्वीला गजराज ही क्यों न हो, किंतु उसका के ऊपर जो महावर होता है, उसका मालिक होता है, वो उसको तीक्ष्ण अंकुश लगाता है दंड का, उससे भी वो उसे अनुकूल कर देता है। सर्पादि दशन से कोई विषैला क्यों ना हो गया हो, उसके विष को भी मंत्रादि प्रयोग से रोका जा सकता है। एवं रीत्या इस प्रकार समस्त पदार्थस्य, समस्त संकटस्य, सर्वस्य पद का अर्थ है समस्त संकट, शास्त्र विहितम औषधम अस्ति। शास्त्र दिशा निर्दिष्ट, शास्त्र प्रतिपादित औषध है, उपचार है। किंतु लेकिन मूर्ख के लिए, मूर्ख की मूर्खता को दूर करने की कोई औषधि नहीं है ना। सभी की बीमारी, या बीमारी का अर्थ ये नहीं है, सभी की समस्याएं सॉल्व की जा सकती हैं, किंतु एकमात्र मूर्ख व्यक्ति है, उसकी समस्या कभी हल नहीं की जा सकती। मैंने कल भी बताया था, अपुत्रस्य गृहं शून्यम चिर शून्यम नास्ति यस्य तन्मित्रम मूर्खस्य दिशः शून्याः सर्वं शून्यम। दिशा सद्गुण निर्देशन है, मूर्ख के सभी प्रकार के मार्ग बंद हो जाते हैं। मूर्ख के
सर्वम शून्यम दरिद्रस्य, ये बात। तो इसलिए आचार्य भर्तृहरि इस श्लोक के माध्यम से ये बतलाना चाहते हैं कि यदि कोई मूर्ख आपके जीवन में पड़ जाए और मिल जाए, समाज है ना, ये रंगमंच है। यदि यदि कोई समाज में आपको मूर्ख मिल जाए, तो मूर्ख की मूर्खता के लिए आप अपने लक्ष्य को छोड़ दें और उस मूर्खता का प्रतिशोध दें, ये भर्तृहरि आज्ञा नहीं देते। जितना मूर्ख के पास आप जाएंगे उतने ही मूर्ख बनते हैं, है ना। सज्जन को और किंचित सज्जन को आप समझा सकते हैं, किंतु पूर्ण रूप से जो मूर्ख है उससे बात करना भी व्यर्थ है, उसको समझाना भी व्यर्थ है। यही बात, विविध प्रकार के लोगों को आप समझा सकते हैं, किंतु जो जड़ है, मूर्ख है, उसको समझाना बड़ा कठिन है। क्योंकि जो मूर्ख है व्यक्ति है, वो हर बात को के मध्य में व्यवधान उत्पन्न करेगा, है ना। ये अब यहाँ कुछ शब्द आए हैं, तो देखिए हुतभुक जो है, हुतम भूते की हुतभुक, प्रत्यय हो गया, ठीक है। और समदह जो शब्द है, मदीन सहित समदह, तीन तुल्यम बहुब्रीहि समास हुआ है। और गर्दवा रासवा खरा अमर कोश का वचन है, तो गर्दव शब्द, रासव, खर, ये पर्याय है। और कुछ समास हैं, सत्यो वारयितुम जलेन हुतभुक क्षत्रेण सूर्यातपः, सूर्यस्यात्मः नागेन्द्रो निशितांकुशेन, तो निशितश्चासु अंकुशः निशितांकुशः। समदो दंडेन गो गर्दभो, तो आप देखें गौश्च गर्दभश्च इति गो गर्दभो, द्वंद्व समास करेंगे इतरेतर द्वंद्व। इस प्रकार का आप कर सकते हैं। और विविध जो शब्द है, विविधैः मंत्र प्रयोगैः, मंत्राणाम प्रयोगाः मंत्र प्रयोगाः, विविध जो शब्द है, तो वी का अर्थ करेंगे विशिष्टा, विधा का अर्थ करेंगे प्रकार। तो विशिष्टा प्रकार येषु ते विविधा, सही ही विविध बहुब्रीहि समास, ये शब्द होते हैं। शार्दूल विक्रीडित छंद है, अर्थ अत्यंत स्पष्ट है, कोई ऐसा शब्द नहीं जो क्लिष्ट हो। भवतां यदि प्रश्नस्ति चेत् प्रष्टुं शक्यते, नो चेत् अत्रैव विरमामि। धन्यवादः। आचार्यः, अस्तु।